या ब्रह्माच्युत शंकर प्रभृतिभिः देवै सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा शुक्लां ब्रह्म विचारसार परमां आद्यां जगद्व्यापिनीं वीणा पुस्तकधारिणीं अभयदाम् जाड्यान्धकारापहां हस्ते स्फाटिकमालिकां विदधतीं पद्मासने संस्थितां वन्दे तां परमेश्वरीं भगवतीं बुद्धिप्रदां शारदां गीतम् पूर्वम् अहं गायामि अनन्तरं श्रुत्वा श्रुत्वा भवन्तः भवत्याः गायन्तु। देववाणीं वेदवाणीं मातरं वन्दामहे चिरनवीनां चिरपुराणीं सादरं वन्दामहे देववाणीं वेदवाणीं मातरं वन्दामहे दिव्य संस्कृतिरक्षणार्थं तत्परा भुवने भ्रमन्तः लोकजागरणाय सिद्धा संघटनमन्त्रं जपन्तः इति परालक्षैकनिष्ठा भारतं सेवामहे देववाणीं वेदवाणीं मातरं वन्दामहे भेदभावनिवारणार्थं बन्धुतामनुभावये मां कर्मणा मनसा च वचसा मातृवन्दनमाचरे विरहिता मोदामहे
पालयित्वा दर्शयेम जीवनं संस्कृतहितार्थं सर्पितं मन्यामहे देववाणीं वेदवाणीं मातरं वन्दामहे वयं साध्यं लक्ष्यमेतत् संस्कृतेन आराधयन्तः त्यागधैर्यसमर्पणेन नवलमितिहासं लिखन्तः जन्मभूमि समर्चनार्थं जन्मभूमि समर्चनार्थं सर्वतः स्पन्दामहे देववाणीं वेदवाणीं मातरं वन्दामहे भारतं सेवामहे विरहिता मोदामहे सर्पितं मन्यामहे सर्वतः स्पन्दामहे। धन्यवाद। अत्र एकम् उदाहरणम् उक्तमस्ति। एषः दन्तफेनः दन्तधावनं करोति। एषः दन्तफेनेन दन्तधावनं करोति। अधः वाक्यानि सन्ति। एकेकेन उत्थाय एकमेकं वाक्यं वक्तव्यम्। प्रथमं वाक्यं कः वदेत्? सामूहिकं न, एकः उत्थाय वदेत्। हस्तेन अपि शक्यते, एकेन हस्तेन न शक्यते वा? दण्डेन शुल्कं ताडयति। रामः बाणेन रावणं मार्तवान्। शिक्षकः सुधाखण्डेन कृष्णफलके लिखति। बहु शीघ्रतया भवान् वक्तुं प्रयत्नं करोति। किमर्थं? तेन उच्चारणे समस्या भवति। अग्रे सैनिकः खड्गेन शत्रुं मारयति। सः अस्ति, भवान् अस्ति। भवान् स्यूतेन वस्तूनि आनयति। कृपया जमसेन शर्करां परिवेशयतु। चित्रकारः ऊर्जः चित्रं लिखति। ऊर्जेण सैनिकः खड्गेन शत्रुं मारयति। पाचकः कूष्माण्डेन संयामं करोति। अग्रे ये यैः न उक्तं ते उत्थाय वदन्तु। कर्मकरः शूर्पेण धान्यं स्वच्छीकरोति। सावधानीपूर्वकं सुगतः घटेन जलम् आनयति। अग्रे यैः न उक्तं ते कृपया उत्थाय वदन्तु। द्वादश क्रमाङ्कस्य वाक्यं। माता काष्ठेन द्वादश क्रमाङ्कस्य। इदानीं कार्पासेन वस्त्रं कुर्वन्ति। कार्पासेन वस्त्रं कुर्वन्ति।
माता काष्ठेन पाकं करोति पूगम इत्युक्ते जानाति वा? जानाति? पूगी फलम, सुपारी 15 गर्धवः सः मां संशयेन दृष्टवान् सर्वदा आत्मविश्वासेन कार्यं करणीयं, करणीयं न करणीयं। हाँ, नर्तकी हाँ अग्रे तोषितवती हाँ अग्रे 18 क्रमाङ्कस्य वाक्यं जनानाम् अपवादेन जीतः रामः सीतां परित्यक्तवान्। हाँ भवान् अभ्यासेन सर्वं साधयति। माता शाटिकायाः न शाटिकायाः अञ्चलेन पुत्रस्य मुखं मार्जयति। बालकः निर्यासेन चित्रं लेपितवान् निर्यासा इत्युक्ते जानाति वा? निर्यासा इत्युक्ते जानाति? गोंद, गोंद। रजकः समीकरेण वस्त्रस्य समीकरणं करोति। भवतः आदेशेन एव सर्वाणि कार्याणि सिद्ध्यन्ते। बहु समीचीनं। हाँ अग्रे अग्रे यही वाक्यं न उक्तम्। हाँ अत्र बहवः सन्ति याः न उक्तवत्यः न अत्र अत्र क्रमेण एकेन क्रमेण वदतु। जिह्वया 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 सर्वे शृण्वन्तु अत्र अवधानं कुर्वन्तु। मया वक्तव्यं नास्ति एतस्य अर्थः अहम् एकां पङ्क्तिं रिक्तं करोतु। पृष्ठभागं गच्छतु। हाँ वदतु द्वितीया पङ्क्ति। आम् पादरक्षया पादरक्षया इति वदतु। याः रक्षया अत्र अत्र समाप्तं नास्ति। आम् पृष्ठभागे वाक्यं वक्तव्यं पञ्चमं वाक्यं। अन्ये वदन्तु। चोरः कुञ्चिकया तालम् उद्घाटितवान्। अहं लेखन्या पत्रं लिखामि। अग्रे अंकन्या भगिनी कर्तर्या कागदं कर्तितवती। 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 अग्रे वदतु। भवती वदतु भवती वदतु। नवम वाक्यं तृतीय विभक्ति प्रयोगः। वदतु वदतु। दशमं वाक्यं
प्रयत्नं करोतु। अहं समानन्या स्वच्छतां करोमि। एषा अग्रे हाँ अग्रिमं वाक्यं वदतु। अहं त्रिचक्रिकाया तत्रं गच्छामि। त्रिचक्रिकया भीमः गदया दुर्योधनस्य अङ्गं कृतवान्। हाँ तथा शनैः शनैः वदन्तु सर्वे। हाँ अग्रे भवती वदतु वाक्यं। बालिका बालिका पाञ्चालिकया क्रीडति। हाँ भवती मरीचिकया व्यञ्जनं कर्तुं शक्नोति। हाँ भवती वदतु। सा अनुमत्या अपि घृणा नहीं भवान् नास्ति वाक्यं वदतु। हाँ षोडशं वाक्यं। सा अनुमत्या अनुमत्या विना अत्र प्रविष्टवती। हाँ पृष्ठे वार्ता न भवेत्। हरि ओम्। हाँ भवान् दूरभाषाया शरवान् सूचयतु। दूरभाषया अग्रे अध्यापकः त्वरया कुत्रापि गतवान्। हाँ हाँ अग्रे अग्रे 18 असूयया कन्यां ददति। हाँ अग्रिमं वाक्यं। नौकया प्रयाणं करणीयम्। हाँ हाँ यही न उत्तम ते कृपया वदन्तु। 20तमं वाक्यं। सा सर्वदा गम्भीरतया किमपि चिन्तयति। गभीरतया गंभीरतया नास्ति। गभीरतया हाँ केवलं इच्छया कार्येण द्वौ किमर्थं वदतः? एकः एकाग्रं। केवलं इच्छया कार्यं न भवति। हाँ माता ईल्या शाकं कर्तयति। हाँ अनिलचुल्या आम् हस्तिपकः शृङ्खलया गजस्य पादं बध्नाति। सामान्यतः सर्वे घट्यः समयं जानन्ति। घट्या प्रधानमन्त्री विमानेन प्रयाणं करोति। हाँ सः सौचिकः जीवनयन्त्रेण वस्त्रं निद्यति। अग्रे आसन्दः रिक्तः तत्र आगच्छन्तु। हाँ तृतीयं वाक्यं। सर्वे कंकतेन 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 केशालङ्कारं कुर्वन्ति। हाँ शीतकाले उष्णजलेन स्नानं कुर्मः। हाँ वदन्तु द्वितीय। कर्मकरेण वस्त्राणि क्षालयति। भगिनी वृत्ततैलेन पाकं करोति। जनाः मृत्तैलेन मृत् जनाः लोकयानेन यानं कुर्वन्ति। माता वस्त्रे हाँ इदानीं माता वस्त्रेण शिशुम् आच्छादयति। आच्छादयति। शिशुः क्रीडनकेन क्रीडति। वीराः आयुधेन युद्धं कुर्वन्ति। सुधापूर्वेण स्वर्गं करोति। पूर्णेन स्वर्णकारः स्वर्णेन आभरणं करोति। भगिनी पुष्पेण मालां करोति। पुष्पेण यः मम गृहे कदलीफलेन रसायनं कृतवान्
तक्षकः काष्ठेन आसन्दं करोति आतुरः धूमशकटेन मद्रासनगरं गतवान् बालकः उपलेखनेन पुस्तकं पठितवान् नचिकेतः धैर्येण यमस्य समीपं गतवान् महोदय धूमशकटं किम् रेल यानम् आवश्यकं पुरातनकाले धूमशकटः आसीत् इदानीं नास्ति आपके रेल को क्या बोलेंगे? आपके रेल को क्या बोलेंगे? रेल यानेन पर्वदिने आम्रपाणेन गृहस्य मुख्यद्वारम् अलङ्कुर्वन्ति दक्षिण भारते नारिकेलेन उपसेचनं कुर्वन्ति उपसेचनं पाठितमस्ति उपसेचनं भोजनपदार्थः चटनी मम माता क्षीरेण पयोहिमं करोति पयोहिमं स्मर्यते भक्तः पुष्पेण देवं पूजयति कर्मकरः लवित्रेण दृढं वर्धयति लवित्रेण अर्चकः कर्पूरेण पूजां करोति चोरः रन्ध्रेण अङ्कः दृष्टवान् वृद्धः दण्डेन शूनकं ताडयति शू नास्ति शुनकं शूनकं ताडयति वयम् उष्णजलेन स्नानं कुर्मः पाचकः छुरिकया आकानि कर्तयति भाग्यवती द्विचक्रिकया आगच्छति प्रधानमन्त्री विमानेन प्रयाणं करोति मातः कप्सेन घृतं परिवेशयति अहं फेनकेन वस्त्रं क्षालयामि सर्वे नास्कया गन्धं जिघ्रन्ति आम् अग्रे समाप्तं अहं जिह्वया रुचिं जानामि आम् अग्रे एषा स्तूयः स्यूतेन एतत् जातमस्ति सर्वे संस्कृतेन वार्तालापं कुर्वन्ति हिन्द्यां न अग्रे हाँ सर्वे पठन्तु सामूहिकरीत्या हाँ मध्ये एव उत्साहभंगः जातः देव
भविष्यत् कालः सः मद्यं पास्यति सासि सः नास्ति शनैः शनैः वदन्तु वृष्टियुतकम् वृष्टियुतकम् पितामहः पितामही पितामही मातामही पितृव्यः मातुलः मातुलानि पुत्रः पुत्री भ्राता भगिनी अनुजः अनुजा केशवः
पर्णः हरितवर्णीयः केशरवर्णः काषायवर्णः अपि उच्यते पाटलपुष्पं गुलाब कपिलवर्ण सम्यक् अस्ति हाँ कपिलः कपिला धेनुः भवति सा शुभकरी इति उच्यते अस्माभिः भूतकालस्य अपि अभ्यासः कृतः आसीत् गतवान् गतवती गतव इत्यादि किन्तु तेषां रूपाणि स्मर्तव्यानि इति अपि आवश्यकं नास्ति वर्तमानकाले वाक्यं रचयित्वा अन्ते स्म इति योजनेन भूतकालः भवति अतः सः उपायः सरलः अतः अहं भोजनं करोमि स्म इति उक्तं चेत् भूतकालः जातः वर्तमानकालस्य वाक्यानि स्मर्यन्ते एव अतः सः उपायः आचरणीयः यदि भूतकालीन क्रियापदानि न स्फुरन्ति तर्हि द्वितीयम् अव्ययपदानां पाठनं कृतं तत्र यदा तदा इति अभ्यासं कुर्मः यदा अश्वः आगच्छति अश्वारो तदा अहम् अश्वारोहणं करोमि यदा परीक्षा भविष्यति तदा अध्ययनं करिष्यामि यदा तदा सर्वे एकैकं वाक्यं रचयन्तु यदा रेलयानम् आगमिष्यति तदा यात्री गमिष्यति यदा तदा वदन्तु वाक्यानि यदा शिक्षकः आगच्छति तदा अहं पठामि यदा सूर्योदयः भवति तदा पक्षिणः कलरवं कुर्वन्ति यदा अवकाशः प्राप्स्यामि तदा अहं गृहं गमिष्यामि यदा पाठं चलिष्यति तदा अहं विद्यालयं गच्छामि यदा गङ्गातटे गच्छामि तदा दृश्यं पश्यामि मम युतकं मम तो करांशुकम् अस्ति युतकं नास्ति मम करांशुकं पुरातनम् अस्ति कस्य करांशुकं नूतनम् अस्ति पूर्णं वाक्यं वदतु उत्थाय वदतु मम करांशुकं नूतनम् अस्ति भवतः युतकं नूतनं वा पुरातनम् उत्तरं वदतु भवतः युतकं नूतनं वा पुरातनम् नहीं भवान् न पृष्ठभागे हाँ हाँ पुरातनम् अस्ति इति वदतु नूतनं नास्ति चेत् पुरातनम् हाँ तो कस्य कस्य वस्त्रं नूतनम् अस्ति ते कृपया क्रमेण वदन्तु कस्य कस्य वस्त्रं नूतनम् अस्ति मम वस्त्रं क्रमेण
मम वस्त्रः वस्त्रम वस्त्रं नूतनम् नूतनम नूतनम् अस्ति। अस्ति। मम वस्त्रं नूतनम् अस्ति। कै किं वस्त्रम इति वस्त्रस्य नाम स्वीकरणीयम्। कस्य कस्य वस्त्रं पुरातनम् अस्ति। हाँ, कस्य कस्य वस्त्रं पुरातनम् अस्ति। हाँ, मम दूरवाणी दूरवाणी पुरातनी अस्ति। मम शरीरं पुरातनम् अस्ति। ओ उत्तमम्। हाँ, नूतनं पुरातनं प्रयोगः करणीयः। मम युतकं नूतनम् अस्ति। हाँ, मम स्यूतः पुरातनम् अस्ति। पुरातनः अस्ति। पुरातनः अस्मि। पुरातनः अस्ति। मम घटी नूतना नूतन घटी इति वक्तुं शक्यते। सामासिक शब्दः करणीयः। नूतन घटी पुरातन स्यूतः। मम भारतवर्षस्य पुरातनम् अस्ति। मम भारतदेशः पुरातनः। मम देशः पुरातनदेशः इति वदतु। मम देशः पुरातनदेशः। नूतन केंद्रम अस्ति। नूतन केंद्रम पुरातन स्यूतः। मम आसन्दः पुरातनम् अस्ति। नहीं, पुरातन आसन्दः अस्ति। नहीं, पुरातन आसन्दः। सनातन धर्मः पुरातनम् अस्ति। न पुरातन धर्मः सनातनः। पुरातन नगरः न पुरातन नगरं। पुरातनं नगरं बनारसः। पुरातन नगरं बनारसः। बनारसः। मम द्विचक्रिका पुरातनी अस्ति। न पुरातन द्विचक्रिका। पुरातन द्विचक्रिका। अहम बहु वदामि किंचित पाठयामि। बकासुरः बहु खादति स्म। मनमोहन सिंहः किंचित वदति स्म। बहु किंचित शब्द प्रयोगः वाक्य प्रयोगः करणीयः। महोदयः बहु पाठयति, अहं किञ्चित् शृणोमि। बहु युवकाः बहु दूरवाणीं पश्यन्ति। वृद्धाः किंचित एव पश्यन्ति। रुग्णालये बहु औषधानि सन्ति। पुस्तकालये बहु पुस्तकानि सन्ति। बहु क्रीडामि किञ्चित् पठामि। समितपात्रा बहु वदति। कः किंचित वदति? सर्वे तु बहु वदन्ति एव दूरदर्शने। राहुल गांधी बहु निरर्थकः वदति। निरर्थकं निरर्थकं इह कक्षायां बहु व्यजनम् अस्ति। इह कक्षायां बहु व्यजनम् अस्ति। कः कक्षा? अस्य
प्रकोष्ठे इति वदतु। प्रकोष्ठे प्रकोष्ठे बहुव्यजनानि सन्ति। सूचना अस्ति अस्मिन् विषये अनन्तरं मध्ये वयं बहु पाठयामः किन्तु किञ्चित् स्मरामः। हरि ओम। एका सूचना अस्ति यदस्ति अस्मिन् पत्रके प्रतिदिनम् उपस्थिति भवति भवताम् एवम् अस्ति यत्र कुत्रापि आङ्ग्लभाषया लिखितम् अस्ति तत् सम्यक्तया पश्यन्तु भवन्तः कि सम्यक् अस्ति न वा। यत्र आङ्ग्लभाषा अस्ति तस्य अग्रे कर्तनं न करणीयम्, अग्रे केवलं हिन्दीभाषायां पुनः लेखनीयं। कारणं प्रमाणपत्रस्य उपरि यदा नामलेखनं भविष्यति तदा एवं न भवति, दोषः अस्ति। अस्तु, पुनः हिन्द्यां लिखितम् अस्ति तदपि पश्यन्तु शुद्धम् अस्ति न वा। अस्तु, स्वकीय नाम इतोपि संस्थायाः नाम यदा गच्छति भवतां पार्श्वे हस्ताक्षरस्य कृते तदा पश्यन्तु। अस्तु, धन्यवादः। कार्यालय द्वारा वसुधा बहुवाक्यानि वदन्ति। वसुधा वामना अस्ति। उन्नता का अस्ति, एषा उन्नता अस्ति। उत्तिष्ठतु। वसुधा वसुधे वसुधे तस्याः पार्श्वे तिष्ठतु। तस्याः पार्श्वे मुखं तत्र करोतु। उभयोः मुखं तत्र भवेत्। हाँ, भवत्याः नाम किं? मम नाम रोशनी। मम नाम रोशनी। रोशनी। एषा वसुधा, सा रोशनी। रोशनी उन्नता, वसुधा वामना। गच्छतु। तो अत्र ये उपस्थिताः तेषु कः कः उन्नतः, कः कः उन्नतः अस्ति, सः उत्तिष्ठेत्। उत्तिष्ठतु। हाँ हाँ हाँ, तस्य नाम वदतु। हाँ, बृहस्पतिः उन्नतः अस्ति। कः वामनः अस्ति? वामनः कः अस्ति? आम्, उन्नतः वामनः इति शब्दप्रयोग, इदानीं वाक्यप्रयोगाः भवेयुः। भवान् आम्, अने वस्तूनि अपि सन्ति। वृक्षाः अपि पादपः वामनः, वृक्षः उन्नतः। आम्, कुत्र अस्ति इति सर्वे न जानन्ति। कुतुब मीनार इति सर्वे जानन्ति। आम्, भवनम् उन्नीतं कुटीरं वामनं। नीडम् उन्नतं वा वामनं वा? अतः प्रश्नः अपि कर्तुं शक्यते। वाक्यम् इत्युक्ते प्रश्नार्थकमपि भवितुमर्हति। हाँ, युवकः उन्नतः, शिशुः वामनः। श्रुतिः उन्नतः अस्ति, श्रुतिः उन्नतः अस्ति, स्मृतिः
वामतः अस्ति स्मृति स्मृति कथम उन्नता भविष्यति श्रुति वेद उन्नता अस्ति न कथम उन्नता हिमालयः उन्नतः अस्ति विन्ध्याचलः वामतः अस्ति। हाँ, एषा उत्पीठिका दीर्घा अस्ति। एषा उत्पीठिका दीर्घा अस्ति। ह्रस्वा का अस्ति? दीर्घः ह्रस्वः। वर्तनी दीर्घा। ई इति वर्तनी दीर्घा, इ इति वर्तनी ह्रस्वा। अतः दीर्घम ह्रस्वम। वाक्यानि रचयन्तु। रेल्यानं दीर्घम् अस्ति, आम्। कार्यानं ह्रस्वम् अस्ति। ह्रस्वम् अस्ति। लोकयानं दीर्घं चतुश्चक्रिका व कार्यानं ह्रस्वम्। ह्रस्वम्। विश्वविद्यालय दीर्घम अस्ति संकायस्य संकायः। विश्वविद्यालयः संकायः। तत् दीर्घत्वं नास्ति, तत्र व्यापकत्वम् अस्ति। हाँ, अतः दीर्घत्वं वक्तुं न शक्यते। राजीव गांधी परिसरः मिर्जापुरः दीर्घः अस्ति। काशी हिन्दुविश्वविद्यालयः लघु अस्ति। नहीं, लघु विशालम् इति नास्ति। अहं किं वदामि, दीर्घः ह्रस्वः। उदाहरणार्थम् अस्य प्रकोष्ठस्य दीर्घत्वं 100 फीट स्यात्। प्रकोष्ठस्य दीर्घत्वं ह्रस्वत्वं दीर्घत्वं। आम्, नौका ह्रस्वा अस्ति। न विशालः, तत्र दीर्घता नास्ति। संगणकः दीर्घम् अस्ति। न संगणकः कुत्र दीर्घ? राजमार्गः दीर्घः। राजमार्गः दीर्घः। ग्राममार्गः ग्राममार्गः ह्रस्वः। शुक्लयजुर्वेदः दीर्घमस्ति रुद्रष्टाध्यायी लघु पुनः वदतु। शुक्लयजुर्वेदः वेदः अस्ति, अतः दीर्घः अस्ति। दीर्घः अस्ति। रुद्रष्टाध्यायी ह्रस्वः अस्ति। दीर्घत्वं ह्रस्वत्वं। हस्तिः गजः स्थूलः अस्ति। कृशः कः अस्ति? हरिणः कृशः अस्ति। गजः स्थूलः अस्ति। स्थूलः कृशः। वाक्यानि रचयन्तु। स्थूलः कृशः। नहीं, कुंभकर्णं कः दृष्टवान्? तस्य निद्रा दीर्घा आसीत्। स्थूलं त्वं नहीं, वाक्यं रचयितुं शक्यते। लता कृशा भवति। वृक्षः स्थूलः भवति। वस्तूनि पक्षिणः
के स्थूला के कृशा सूक्ष्म स्थूल कृशः अहम स्थूला अस्ति भवत्या कृषिका अस्ति भवत्या का हम मोटे हैं नहीं भवत्या का भवत्या नास्ति गोलदीपः स्थूलः दंडदीपः कृशः रेलयानं स्थूलमस्ति रेलयानं दीर्घमस्ति स्थूलं कुत्र अस्ति कंसः स्थूलः अस्ति कदलीफलं कृशः अस्ति अस्तु अहं स्थूलः अस्मि किन्तु मम पत्नी कृशा अस्ति गीतं गायामः अवनितलं पुनरवतीर्णा प्रतिदिनम् एषा सूचना दातव्या भवति भवन्तः न स्मरन्ति अवनितलं पुनरवतीर्णा अवनितलं पुनरवतीर्णा अवनितलं पुनरवतीर्णा स्यात् संस्कृत गंगाधारा धीर भगीरथ वंशोऽस्माकं वयं तु कृत निर्धारा वयं तु कृत निर्धारा निपततु पंडित हर शिरसि प्रवहतु नित्यमिदं वचसि प्रविशतु वैयाकरणमुखम् पुनरपि वहताज्जनमनसि पुत्रसहस्रं समुद्धृतं स्यात् पुत्रसहस्रं समुद्धृतं स्यात् यान्तु च जन्म विकारा धीर भगीरथ ग्रामं ग्रामं गच्छ
संस्कृत शिक्षां यच्छाम सर्वेषामपि तृप्तिहितार्थं सक्लेशं नहि गणयेम स्वक्लेशं नहि गणयेम कृते प्रयत्ने किं न लभेत कृते प्रयत्ने किं न लभेत एवं सन्ति विचारा या माता संस्कृति मूला यस्याः व्याप्तिः सुविशाला वाङ्मय रूपा सा भवतु लसतु चिरं सा वाङ्माला सुरवाणीं जनवाणीं कर्तुं सुरवाणीं जनवाणीं कर्तुं यतामहे कृतशूरा अवनितलं पुनरवतीर्णा स्यात् अवनितलं पुनरवतीर्णा सुंदरः बालकः शृण्वन्तु केवलं सुंदरी बालिका केवलं शृण्वन्तु सुंदरी सुंदरं पुष्पम् उभय सर्वत्र त्रिषु स्थानेषु एकः एव शब्दः किन्तु लिंगं भिन्नं भिन्नं सुंदरः बालकः सुंदरी बालिका सुंदरं पुष्पम् अतः तस्य अभ्यासः करणीयः एकम अस्ति विशेषणं सुंदरः इति विशेषणं कस्य बालकस्य अतः बालकः विशेष्य अतः विशेष्य विशेषणं यथा विशेषस्य लिंगं तथा विशेषणस्य लिंगम् अतः लिंगं समानं भवेत् वचनम् अपि समानम् अस्ति प्रथम वचने बालकः बालिका पुष्पम् अतः एक वचनम् अस्ति अतः वचनं समान लिंगम
विशेषणस्य विशेषस्य च समानम्, उभयोः वचनं समानं, विभक्तिः अपि समाना। सुंदरम पुष्पम विभक्तिः समाना, तो लिंगम समानम, वचनम समानम, विभक्तिः समाना। तदा संबंधत्रयमस्ति विशेषण विशेष्ययोः मध्ये। अतः विचिन्त्य वाक्यानि रचनीयानि। वयम् आदौ अभ्यासं कुर्मः। तस्य यथा लिंगम तथा विशेषणस्य लिंगम। हाँ, अत्र युवकः इति अस्ति। एकं वाक्यं रचनीयम्। उत्तमः युवकः अस्ति इति एकं वाक्यम्। अग्रे सर्वे वदन्तु, एकैकः उत्थाय वदेत् योग्यः योग्यः युवकः अस्ति। हाँ, प्रसिद्धः युवकः अस्ति। सुशीलः युवकः अस्ति। वीरः युवकः अस्ति। वीरः युवकः अस्ति। समीचीनः युवकः अस्ति। उन्नतः युवकः अस्ति। इदानीं प्रसिद्धः, वीरः, सज्जनः, श्रेष्ठः दक्षिणभागे इतोपि अस्ति। सुंदरः, वाचालः दक्षिणभागे अस्ति। सूची सबलः युवकः अस्ति। उन्नतः युवकः अस्ति। सर्वगुणसम्पन्नः युवकः अस्ति। नहीं, एक वचनम। निपुणः छात्रः, निपुणा छात्रा, सुन्दरं मित्रं। नहीं, इदानीं केवलं पुल्लिङ्गस्य। एकेकेन क्रमशः वाक्यानि वक्तव्यानि। मध्ये एव शब्दं स्वीकृत्य उत्तम, आदौ वामभागे उत्तमा इति अस्ति। हाँ, तस्य प्रयोगः करणीयः। उत्तमा महिला अस्ति। अग्रे अरे योग्या महिला अस्ति। भवान् क्रमं न पश्यति वा? विनम्रा महिला अस्ति। प्रिया महिला अस्ति। उन्नता महिला अस्ति। आम्, सुशीला महिला अस्ति। चतुरा महिला अस्ति। अयि सर्वे एकस्मिन् समये न वा वदन्तु। क्रमेण क्रमेण एषः उत्थितवान्, भवान् उपविशतु। किमर्थम् उपविष्टवान्? पूर्णं वाक्यं वदतु। सुन्दरी महिला अस्ति। वाचाला महिला अस्ति। आम्, तथा उच्चारणं करणीयं शनैः शनैः। स्थूला महिला अस्ति। विशिष्टा महिला अस्ति। आम्, कृतज्ञा महिला अस्ति। युवत्यः किमपि न वदन्ति। क्रियाशीला महिला अस्ति। एतत् सर्वं दृष्ट्वा एव वक्तव्यमस्ति। निपुणा महिला अस्ति। श्रेष्ठा महिला अस्ति। समीचीना महिला अस्ति। चपला महिला। उत्तमं मित्रम् अस्ति। योग्यं मित्रम् अस्ति। समीचीनं मित्रम् अस्ति। चतुरं मित्रम् अस्ति। प्रसिद्धं वीरं मित्रम् अस्ति। द्वयमपि न, एकमेव पर्याप्तं। सुन्दरं मित्रम् अस्ति। यदि हरि ओम्, यदि द्वयम् उपयुज्यते चेत् च इति वक्तव्यम्।
प्रसिद्धं वीरं च मित्रं सुंदरम मित्रम अस्ति सज्जनं च श्रेष्ठं मित्रम् अस्ति दक्षिणभागे अस्ति स्थूलं मित्रम् अस्ति चपलं मित्रम् अस्ति विशिष्टं मित्रम् अस्ति कृतज्ञं मित्रम् अस्ति निपुणम मित्रम अस्ति चतुरं वाचालं च मित्रम् अस्ति स्त्रीलिंगे नपुंसकलिंगे पुल्लिंगे च अस्माभिः वाक्यानि रचितानि इदानीम् एकवचनम् अस्ति बहुवचने वाक्यानि वक्तव्यानि अथवा इदानीम् एतत्तु दृष्ट्वा वाक्यानि उक्तानि इदानीं स्वप्रतिभया सर्वे वाक्यानि रचयन्ति कृशाः पत्राणि सन्ति कृशाः पत्राणि सन्ति कृशाणि पत्राणि कृशाणि पत्राणि अर्थं वाक्यं करणीयं चेत् कीदृशः कीदृशं तिलकं योजितवान् भवान् कीदृशं तिलकं योजितवान् भवान् तिलकं कस्य मस्तके अस्ति मम प्रश्नः अस्ति कीदृशं तिलकं योजितवान् भवान् चन्दनस्य तिलकं योजितवान् कीदृशं प्रश्नः करणीयः कीदृशम् इदानीं वाक्यानि रचयन्तु धरति धारयति न धरति भवान् धारयतु तादृशः चषकः मम समीपे नास्ति उत्तमं तादृशः चषकः भवतः समीपे कीदृशं सङ्गणकम् अस्ति डेल्टा सङ्गणकम् अस्ति कीदृशं तादृशः आचार्यः नास्ति तादृशः कूपी मम समीपे नास्ति उपनेत्रं धरति भवान् मम सदृशम् ईदृशम् उपनेत्रं भवतः अस्ति किं न मम उपनेत्रं तादृशं नास्ति इति वदतु ईदृशम् उपनेत्रं मम समीपे नास्ति पूर्णं वाक्यं तादृशं उपनेत्रं मम समीपे नास्ति तादृशं द्रोणी मम समीपे नास्ति तादृशी द्रोणी इदानीं विशेषण विशेष संबंधः पाठितः तस्य प्रयोगः करणीयः अद्य प्राणिनः के के भूतले सन्ति एतेषां स्मरणं कुर्मः प्राणिनः भूतले के सन्ति एकेन एकस्य नाम उच्चारणीयं यथा गर्दभः मूषकः गजः शुकः पक्षी अस्ति शुकः अहं प्राणी इति उक्तम् एकस्मिन् समये एकः त्वरा नास्ति समयः अस्ति क्रमः आगमिष्यति एकः उत्तिष्ठति चेत् अपरः न उत्थेत्
उत्तिष्ठेत् गजः गजः सर्पः एकेनैव सर्वं न वक्तव्यम् कुक्कुटः सिंहः कुक्कुटः प्राणी अस्ति वा पक्षी अस्ति अश्वः श्वानः रामसिंहः का भल्लूकः हाँ अक्षरः भल्लूकः इदानीं उष्ट्रः हाँ व्याघ्रः सर्पः बिडालः हाँ बिडालः वृषभः मृगः महिषः मयूरः अहं यत् वदामि तत् वदन्ति महिषः शृगालः काकः पक्षी इदानीं शरीरस्य नामानि शरीरस्य भिन्न भिन्न अंगानि सन्ति तेषां नामानि अहं केवलं हस्तं स्थापयामि कः एकेन उत्थाय वक्तव्यं सर्वैः न वक्तव्यं नहीं उत्थाय वक्तव्यं केशः अरे एषः उत्थाय वदति भवान् पृथक् वदति हाँ वदतु वदतु उत्थाय वदतु शिरः हाँ नहीं उत्थाय सर्वे न एकः लोचनं नेत्रं हाँ भ्रू अधरः चिबुकम ग्रीवा वाहन कुर्परः कुर्परः मणिबन्धः करतलः वक्षः उदरम उदरम कटी कटी पृष्ठः पृष्ठः पादः जानुः गुल्फः हाँ चरणम पार्ष्णी उरु हाँ जानू जातम
तो अंगानां नामानि नखः कवच कवच कवचः नास्ति आभूष कवच इति उपरितनं शरीरस्य अङ्गं नास्ति दन्तः नाभि नाभि एकः एकः वदति चेत् सर्वे श्रोष्यन्ति नासिका जातं जातं श्मश्रुः ओष्ठौ जातं न केशाः तु तत् वर्णः तु भिन्नभिन्नः भवति अस्तु पर्याप्तं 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 इदानीं सुभाषितम् अस्माभिः भविष्यत्कालः पठितः अतः भविष्यत्कालस्य क्रियापदानि यस्मिन् सन्ति तादृशं सुभाषितं कीदृशं सुभाषितं यत्र भविष्यत्काल क्रियापदानि सन्ति तादृशं सुभाषितं रात्रिर्गमिष्यति भविष्यति सुप्रभातम् आस्वानुदेष्यति हसिष्यति पंकजश्रीः इत्थं विचिन्तयति कोशगते द्विरेफे हंत हंत नलिनीं गज उच्चहार रात्रिर्गमिष्यति भविष्यति सुप्रभातम् आस्वानुदेष्यति हसिष्यति पंकजश्रीः इत्थं विचिन्तयति कोशगते द्विरेफे हंत हंत नलिनीं गज उज्जहार सर्वे अर्थं जानन्ति इति दृश्यते प्रसिद्धं सुभाषितं तो ये न जानन्ति तेषां निमित्तं वदामि तो कमलपुष्पम् अस्ति कमलपुष्पस्य आकर्षणम् अपि अस्ति कमलपुष्पे परागाः भवन्ति तत्र माधुर्यं भवति तद्माधुर्यम् आस्वादयितुं भ्रमरः गच्छति किन्तु तत्र एव युक्तः भवति आसक्तः भवति कालः गच्छति किन्तु तस्य भानं न भवति यदा सूर्यास्तः भवति तदा कमलपुष्पं संकुचितं भवति भ्रमरः न चिन्तयति सायंकालः जाता इति सः तस्य माधुर्यम् एव आस्वादयितुं प्रयत्नरतः मग्नः अतः लोभवशात् तत्र तिष्ठति सायंकाले पुष्पं यदा संकुचितं भवति तदा सः अन्तः एव तिष्ठति तस्य चिन्तनं किं
प्रातः काले पुनः सूर्योदय भवति, तस्मिन् समये पुनः कमलपुष्पं विकसति। अतः तावत्पर्यन्तम् अहम् अत्रैव भविष्यामि, आस्वादनं करिष्यामि। किन्तु अग्रिमे दिने किं भवति? सूर्योदयात् पूर्वमेव गजः सरोवरं प्रविशति। सः ईश्वराय समर्पयितुं शुण्डया कमलपुष्पम् उत्पाटयति। तेन तत्पुष्पं विकसित पुनः प्रफुल्लितं न भवति, भ्रमरः अन्तः एव बन्धितः भवति। अतः निष्कर्षः कः? मायाजाले न पतनीयम्, अनासक्तिः भवेत्, समयस्य ज्ञानं भवेत्, आसक्तिः मा भवतु, तस्य अपेक्षया वितृष्णा भवेत्। कारणम् एतत् सर्वं नश्वरम्, स्थायित्वं किमपि नास्ति। अतः तत्र आसक्तिः मास्तु इति तस्य आशयः। अस्माभिः क्वा प्रत्ययस्य अभ्यासः कृतः, तस्य आधारेण एकं सुभाषितमस्ति। अकृत्वा परसन्तापम् अगत्वा खलनम्रताम् अनुत्सृज्य सतां वर्त्म यत्स्वल्पम् अपि तद्बहु अकृत्वा परसन्तापम् अगत्वा खलनम्रताम् अनुसृज्य सतां वर्त्म यत्स्वल्पम् अपि तद्बहु अकृत्वा न कृत्वा इति अकृत्वा परसंतापम, पर इति अपरस्य, अपर संतापम, अन्यस्य विषये क्रोधः न करणीयः। अगत्वा खलनम्रता, ये बहु नम्रतां प्रदर्शयन्ति तेषां विषये सर्वदा संशयः करणीयः। ते उत्तमाः न भवन्ति, ते खलाः भवन्ति। अतः अगत्वा खलनम्रतां, तेषाम् अनुसरणं न करणीयम्। तु केषाम् अनुसरणं करणीयम्? अनुसृज्य सतां वर्त्म। वर्त्म एतस्य अर्थः पन्था। सतां, ये सज्जनाः, ये उत्तमाः, तेषां मार्गः अनुसृज्य, अनुसरणं कृत्वा अग्रे गन्तव्यम्। पुनः बहु शीघ्रतया किमपि न प्राप्यते, शनैः शनैः प्राप्यते, शनैः पन्था शनैः कन्था। अतः यत् स्वल्पं प्राप्तं सज्जनानाम् अनुसरणं कृत्वा यत् स्वल्पं प्राप्तं तदपि बहु, तदपि अधिकम्। अतः तत्र असन्तोषः न करणीयः, मार्गः न परिवर्तनीयः, खलानां पृष्ठे न गन्तव्यम्। ते यद्यपि नम्रतां प्रदर्शयन्ति, पुनः अन्येषाम् उपरि क्रोधः सन्तापः अपि न करणीयः, तेषाम् अहितम् अपि न करणीयम्। तेन कदाचित् शीघ्रं किमपि प्राप्तुं शक्यते, किन्तु तत् अहितकरम्। यत् शनैः शनैः प्राप्यते तदेव बहु। सुभाषितद्वयं
समयः तु जातः, अद्य कथा अवशिष्टा। सर्वे भवन्तु सुखिनः, सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः।